नमः। गणानां गणपताय नमः। गुरुवे नमः। एष गुरुवे नमः। महागणाधिपतये नमः। तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्न दन्ति प्रचोदयात्। साक्षि गणपताय नमः। ॐ सुमखस्य गदन्तो कपिलो गजकन्नकलम्बोदरस्य विकटो विघ्नराज धूमकेतोरघ्नदयक्षय नमः। ॐ ज्ञानप्रदाय विद्महे मुक्तिकारणाय धीमहि तन्नो गुरु प्रचोदयात्। गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वर गुरु साक्षात् परब्रह्मं तस्मै श्री गुरुवे नमः। महागणाधिपति पूज्यं करिष्ये। लक्ष्मी गणपताय नमः। प्रणो देवी सरस्वती गणपताय नमः। ॐ नमः शिवाय नमः। स्मिता कुक्षतो सागर सर्वसद्विश्ववसुन्दर ऋग्वेदो अधर्वेदो समरवेदो अधर्वण अङ्गस्य कलशा पूजयं करिष्ये। वन्दे शम्भु उमापतिं सुरगुरुं वन्दे जगत्कारणं निनयनं वन्दे भक्तजनसेवं च वरदं शिवं शङ्करं कैलासवास श्रीकेदारगौरीश्वर स्वामिने नमः। नमस्ते रुद्रवणतयानो रुद्रमृडय ये ते रुद्र शिवा तनो रघोर पापकाशिनी त्रयाणस्तन्वसितमया गिरिशताभिषेकसी येन किं गिरिशस्तु अस्तु विवरस्तु ते शिवं गिरीततं कुरु म एगं पुरुषं जगत् शिवेन वसस्। ॐ नमः शिवाय नमः। श्री केदार गौरीश्वर स्वामी शुद्धाभिषेकं जलाभिषेकम् अमृतसानं समर्पयामि। नमः शिवाय। मम उपतत्ततयच्च यदर्व श्री परमेश्वर प्रीत्या शुभे शुभेन मुहूर्तस्तु। आद्य ब्रह्मणादित्य प्रराट्ये श्वेतवरः कल्पे वैवस्वन्वन्तरे कलियुगे प्रथमपादे जम्बुद्वीपे भरतवरसे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य ईशान्मध्यप्रदेशे गङ्गा गोदावरी कृष्णा महेन्द्र नर्मदेषु अस्मिन् वर्तमाने यौवारिका चान्द्रमानेन संवत्सरे श्रीवत्सस्य विश्ववासनाम संवत्सरमासे मासे पक्षे शुद्धपक्षवासरे गुरुवासरे तुला सङ्क्रान्तमस्वाय गोत्रोदमस्य नमः। नमस्ते अस्तु धन्विने भावभ्यः प्रसन्तन सुसन्त नामधेयस्य सुज्ञान नामधेयस्य संभी नामधेयस्य आयु आक्षरत्वं करिष्य। नमो भगवते रुद्राय जटाधराय नमः स्वाय नमः। गङ्गाधराय नमः स्वाय नमः। गरलकण्ठाय नमः स्वाय नमः। विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ॐ शङ्कराय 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 मङ्गलम्। शङ्करी मनोराय शाश्वताय मङ्गलम्। शङ्कराय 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 मङ्गलम्। शङ्करी मनोराय शाश्वताय मङ्गलम्। अखिलाण्ड कोटि ब्रह्माण्ड नायका श्री केदार गौरीश्वर आनन्द कर्पूर नीराजनम्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। नमः शिवाय नमः। अखिलाण्ड कोटि ब्रह्माण्ड नायक नमः शिवाय नमः। ॐ नमः शिवाय नमः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र आनन्द कर्पूर नीराजन। प्राणाय स्वाहा, ज्ञानाय स्वाहा, ध्यानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये अमृतनैवेद्यं समर्पयामि। ॐ तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दी वायस्तं गण्डस्थं गरुडस्थं गजस्थं। नमः शिवाय नमः। ॐ नमः शिवाय नमः। आनन्दकर्पूर नीराजनम्।